गुरुभ्यो नमः हरिः ओम् तच्छयोरावृणीमहे गातुयज्ञाय गातुयज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शर्णो अस्तु द्विपदे संचतुष्पदे ओम शांति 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 हरिः ओम सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपाद सभूमिं विश्वतो भृत्वा अत्तिष्ठत् दशांगुलं पुरुष एवेदं सर्वं यद्भूतं यच्च भव्यं उतामृतत्तशेषानः यदन्येनातिरोहति एतावानस्य महिमा अतोज्यायागश्च पुरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपाद ऊर्ध्व उदयित् पुरुषः पादोऽस्येहाभवात्पुनः ततो विश्वम्बक्रामत् शासनानशने अभि तस्माद् विराड जायत विराजो अधिपुरुषः स जातो अत्तरिच्यत पश्चाद्भूमिमथो पुरः यत्पुरुषेन हविषा आ देवा यज्ञमतन्वत वसन्तो अस्याशीराज्यम् ग्रीष्म इद्म शरद्धविः सप्त्यासासन् परिधयः त्रिसप्तः समिध कृताः देवा यद्यज्ञन्तन्वाना अवध्नन् पुरुषं पशुं तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अजयन्त शाद्दास्त्रिशयस्य जे तस्माद् यज्ञात् सर्वहुतः संहृतं पृषदाज्यम् पशुगत्स्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च जे तस्माद् जग्गात् सर्वहुतः ऋचस्सामानि यज्ञिरे छन्दागुंसि यज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादस्वा अजायन्त ये केचो भयादतः गावोह जग्गिरे तस्मात् तस्मात् जाता अजावयः यत्पुरुषं ददुः कतिधा व्यकल्पयन् मुखं किमस्य को बाहु का भूरूपादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः उरु तदस्य यद्वैषः पद्भ्यां गुं शूद्र अजायत चंद्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद् वायुरजायत नाभ्या आशीदन्तरिक्षं शीर्ष्णौ द्वौ समवर्तत पद्भ्यां भूमिरिश श्रोत्रात् तथा लोकागम अकल्पयन् वेदाहमेतं पुरुषं महान्तं आदित्यवर्णं तमसस्तु पारे सर्वानि रूपानि विचित्य धीरः नामानि कृत्वा विवदन् यदास्ते धाता पुरस्ताद्यमुदा जहार शत्रुत्पद्विद्वन् प्रदिशश्च तस्रः त्वमेवं विद्वानमृत इह भवति नान्यः पन्थ अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवा तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानशसन्ते यत्र पूर्वे श्राद्धा सन्ति देवाः अद्भ्यं सम्भूत पृथिव्यैरसा आच विश्वकर्मणः समवर्तताधि तस्वत्त्वष्टा विदद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे विदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् त्वमेवं विद्वानमृत इह भवति
नान्यः पन्था विद्यते अयनाय प्रजापतिश्चरति गर्भे अन्तः अजायमान बहुधा विजायते तस्य धीरा परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेधशः यो देवेभ्यो आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नम रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्त देवा अग्रे तदब्रुवन् यस्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे।